श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। यत्पदाम्भोरुहध्यानविध्वस्ता शेषकल्मषः वस्तुतामुपयातोऽहं यामुने यन्नमामि तम्। तद्भवतु दर्शनं मे कनेक्ट् करोतु। अथ काम्यकर्माधिकृतान् निन्दति। गीताभाष्ये द्वितीयाध्याये 24 श्लोकः। इतः प्राक् कर्मयोगे कर्मविषया बुद्धिः कीदृशी भवेत् इति च उपदिश्य तत्र सर्वत्रापि स्ववर्णाच्युतं स्ववर्णाश्रम उचितं काम्यादिकं च निखिलं कर्म सः स्वतः कुर्यात्। एवञ्च मोक्षफलसाधनतया कुर्यात्। यथा बलं कुर्यात्। इदानीं काम्यकर्म अधिकृत अधिकारिणः ये वर्तन्ते ते फलेच्छया एव तत्तादृशं कर्मादिकं कुर्वन्ति। अतः तदर्थं तेषां कृते निन्दावचनम् उपपादयति। अथ काम्यकर्माधिकृतान् निन्दति यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। यामिमां पुष्पितां वाचं प्रवदन्ति अविपश्चितः। हे पार्थ इति संबोधनम्। हे पार्थ, केवलं फलश्रुति विषये एव रताः ये परम् एतत् किमपि नास्ति निखिलं मोक्षैकफलकं भवितुमर्हति इत्येतत्तु नास्ति इत्येवं रूपेण कथयन्तः स्वर्गपराः कामात्मानः इमे स्वर्गपराः अन्यत् किमपि नास्ति इति वादिनः।
ಕೇವಲಂ ವೇದವಾದರತಾಃ ವೇದಃ ಭಕ್ತಿ ಅಗ್ನಿಹೋತ್ರಂ ಜುಹುಯಾತ್ ಸ್ವರ್ಗಕಾಮಃ ಕಾರ್ಯೇರ್ಯಾ ವೃಷ್ಟಿಕಾಮೋ ಯಜೇತ ಇತ್ಯಾದಿ ಫಲಶ್ರುತಿವಾಕ್ಯಂ ವದತಿ ಖಲು ತಾದೃಶ ವೇದವಚನೇಷು ಏವ ರತಾಃ ಸ್ವರ್ಗಾದಿ ಸುಖಾದಿಕಂ ಯದ್ವರ್ತತೆ ತದ್ವಿನಾ ಅನ್ಯತ್ ಕಿಮಪಿ ನಾಸ್ತಿ ಇತ್ಯೇವಂ ರೂಪೇಣ ಕಥಯಂತಹ ನಾನ್ಯದಸ್ತಿ ಇತಿ ವಾದಿನಃ ಕಾಮಾತ್ಮಾನಃ ಸ್ವರ್ಗಪರಾಃ ಕರ್ಮ ಜನ್ಮ ಕರ್ಮ ಫಲಪ್ರದಾಂ ಕ್ರಿಯಾವಿಶೇಷ ಬಹುಲಾಂ ಭೋಗೈಶ್ವರ್ಯ ಗತಿಂ ಪ್ರತಿ ಯತೆ ಅಸ್ಮತ್ಕೃತೆ ಭೋಗಃ ಭೋಗಗತಿಃ ಐಶ್ವರ್ಯಗತಿಃ ಇತ್ಯಾದಿಕಮೇವ ಅಪೇಕ್ಷಿತಂ ತತ್ಸರ್ವಂ ಅಸ್ಮತ್ಕೃತೆ ಏತಾದೃಶ ಕ್ರಿಯಾ ಸಾಹಸ್ರಯುಕ್ತಾತ್ ಅನುಷ್ಠಾನಾತ್ ಯಜ್ಞಯಾಗಾದಿಭ್ಯಃ ಏವ ಭವಿತುಮರ್ಹತಿ ತದೇವ ಅಸ್ಮತ್ಕೃತೆ ಜನ್ಮನಃ ಕರ್ಮಾನುಗುಣ್ಯೇನ ಫಲಾದಿಕಮಪಿ ಪ್ರಯಚ್ಛತಿ ಇತ್ಯೇವ ವದಂತಃ ಪ್ರವದಂತಿ ಭೋಗೈಶ್ವರ್ಯಗತಿಂ ಪ್ರತಿ ಜನ್ಮ ಕರ್ಮ ಫಲಪ್ರದಾಂ ಕ್ರಿಯಾವಿಶೇಷಬಹುಲಾಂ ಏವ ಇಮೇ ವಿಪಶ್ಚಿತಃ ಪ್ರವದಂತಿ ಪಂಡಿತಾಃ ಯುಕ್ತಿಯುಕ್ತತ್ವೇನ ರೂಪೇಣ ಋಷಿವಚನಾದಿಕಂ ಸೂತ್ರಾದಿಕಂ ಶ್ರುತಿವಚನಾದಿಕಂ ಚ ನಿಖಿಲಮಪಿ ಉಪಾದಾಯ ಸ್ಪಷ್ಟ ಪ್ರತಿಪತ್ತಿ ಪುರಸ್ಸರಂ ಪ್ರಮಾಣಾದಿ ಪುರಸ್ಸರಂ ಚ ಉಪಪಾದಯಂತಿ ಅತಃ ವಿಪಶ್ಚಿತಾಂ ಅಯಂ ಪ್ರವಾದಃ ಪಂಡಿತ ಪ್ರಕಾಂಡಾನಾಂಚ ಏತೇಷಾಂ ಪ್ರಕರ್ಷಂ ಉಪಪಾದನಂ ಅತಃ ಕ್ರಿಯಾವಿಶೇಷಬಹುಲಾಂ ಯದೆ ಇಮೇ ಸ್ವರ್ಗಪರಾಃ ಕಾಮಾತ್ಮಾನಃ ನಾನ್ಯದಸ್ತೀತಿ ವಾದಿನಃ ವೇದವದವಾದರತಾಃ ವಿಪಶ್ಚಿತಃ ಯಾಂ ಇಮಾಂ ಪುಷ್ಪಿತಾಂ ವಾಚಂ ವದಂತಿ ವಾಚಂ ಕರ್ಣಯೋಗ್ಯಾಂ ವಾಚಂ ವದಂತಿ ಪುಷ್ಪಿತಾ ವಾಕ್ ಗ್ರಹಣಯೋಗ್ಯ ವಾಕ್ ಮೋಹಕಂ ವಚನ ಏತದ್ಯಜ್ಞಾನುಷ್ಠಾನಂ ಕರೋತು ಏತಾದೃಶಂ ಫಲಂ ಪ್ರಾಪ್ನೋತಿ ಏತತ್ ಫಲಪ್ರಾಪ್ತ್ಯ ತ್ವದೀಯಂ ಜನ್ಮ ಸಾರ್ಥಕಂ ಭವತಿ ತಾವದ್ವರ್ಷಪರ್ಯಂತಂ ಇಂದ್ರಾದಿ ಭೋಗೈಶ್ವರ್ಯಾದಿಕಮವಾಪ್ನೋತಿ ಅತ್ರೈವ ಭವತ್ಕೃತೆ ಕ್ಲೇಶೋ ವಾ ವೃಷ್ಟಿರ್ನಾಸ್ತಿ ವಾ ತರ್ಹಿ ಕಾರ್ಯೀರ್ಯಾಃ ಅನುಷ್ಠಾನಂ ಕರೋತು ಸುವೃಷ್ಟಿಃ ಸಮಾಯಾತಿ ಧನಸಂಪತ್ತಿರ್ಭವತಿ ಧಾನ್ಯಸಂಪತ್ತಿರ್ಭವತಿ ಭವದೀಯಂ ಜೀವನಂ ಭೋಗಯುಕ್ತಂ ಭವತಿ ಐಶ್ವರ್ಯ ಪುಷ್ಪಿತಂ ಭವತಿ ಇತ್ಯಾದಿ ರೂಪೇಣ ಅಸಕೃತ್ ವದಂತಃ ವೇದಃ ಏತದೇವ ವದತಿ ನಾನ್ಯತ್ ಕಿಮಪಿ ಇತ್ಯಪಿ ಕಥಯಂತಃ ಪುಷ್ಪಿತಾಂ ವಾಚಂ ಕಥಯಂತಃ ವಾಗ್ವ್ಯವಹಾರಂ ಕುರ್ವಂತಃ ಇಮೇ ವಿಪಶ್ಚಿತಃ ಭವಂತಿ ಅತಃ
तद्विषये वेदान्तिभिः सर्वैः अपि परमपुरुषस्य सत्यत्वं परमपुरुष लोकप्राप्तिरेव नित्यसुखावाप्तिः इत्येवं रूपेण विचिन्तयद्भिः आत्मतत्त्वयाथात्म्यज्ञानवद्भिः जागृतैर्भाव्यम्। अतः स्पष्टयति याम् इमां पुष्पितां पुष्पमात्रफलां केवलं पुष्पमेव फलम् इदानीम् एतत् सन्दर्भे किञ्चिदिव आनन्दो भवति इत्येवं रूपेण आपातरमणीयाम् सत्यम् इन्द्रादिलोकः कस्मिन् अपेक्षितः अतः अपेक्षितो इति कृत्वा तत्सर्वम् अनुतिष्ठति प्राप्नोति परन्तु क्षीणे तु पुण्ये पुनरेव अत्र आगन्तव्यम् इत्यादि वचनादिकं तत्रैव विद्यमानं न आलोकयितुं प्रभवति। अतः इमां वाचम् अविपश्चितः अल्पज्ञाः विपश्चितः एव एतत् पण्डितप्रकाण्डाः इव उपपादयन्ति। अतः वदति भोगैश्वर्यगतिं प्रति इदमेव इति वेदवादरताः अविपश्चितः प्रवदन्ति। तत्र अन्वयः नाम पण्डितप्रकाण्डाः इव वयमेव ज्ञानिनः इति मन्वानाः उपपादयन्ति इत्यर्थः। अतः इदं सर्वम् अल्पज्ञानां कथनं पूर्णज्ञानं भवति चेत् वेदवादस्य वचनानां पूर्णज्ञानं भवति चेत् तस्मात् एतादृशी विप्रतिपत्तिः न भवितुमर्हति। अतः इदं निखिलं वाचम् अविपश्चितः अल्पज्ञाः भोगैश्वर्यगतिं प्रति वर्तमानानां प्रवदन्ति भोगैश्वर्यगतिं प्रत्येव विद्यमानाम् इमां एते प्रवदन्ति। के वेदवादरताः वेदेषु मे स्वर्गादिफलवादाः तेषु सक्ताः वेदवचनेष्वेव निरताः तदपि वेदेषु यद्वचनं केवलं स्वर्गादिफलावापकं वदति तत्रैव निरताः स्वर्गादिफलवादाः तेषु सक्ताः नान्यदस्तीति वादिनः तत्संग अतिरेकेण फलबोधकवचनेष्वेव अतिमात्र आसक्तिः। अतः तदतिरेकेण स्वर्गादेः अधिकं फलं न अन्यदस्ति इति वदन्तः कामात्मानः कामप्रवणमनसः इच्छापरिपूर्त्यै कमनाः स्वर्गपराः स्वर्गपरायणाः स्वर्गादिफलावसाने पुनर्जन्मकर्माख्यफलप्रदां क्रियाविशेषबहुलान् तत्त्वज्ञानरहिततया यत् स्वर्गादिफलावसाने पुनर्जन्मकर्माख्यफलप्रदां फलावसाने पुनर्जन्मप्राप्तिः तत्र पुनः कर्मानुष्ठानं तदपि कर्मानुष्ठानम् अधिकादधिकक्रियाविशेषैः युक्तत्वेन रूपेण विद्यमानां तमेव क्रियाविशेषप्रचुराम् इत्यर्थः तेषामेव गतिं वदन्ति भोगैश्वर्यगतिं प्रतिवर्तमानां वदन्ति। यतोहि भोगैश्वर्यसहितमेव जीवनम् अन्यत् किमपि नास्ति। अतः तत्त्वज्ञानरहितमेव तद्वचनं तादृशं वाचं ये प्रवदन्ति ते इति सम्बन्धः ये प्रवदन्ति ते अविपश्चितः ते अविद्वांसः विपश्चिदिव वाणीविलासो भवति परन्तु अविपश्चितः इति तात्पर्यम् अपण्डिताः इमे पूर्णज्ञानिनः न इत्यर्थः।
पूर्णज्ञानित्व सादृश्यं स्वयं विचिन्तयन्तः सरण्या उपपादनं कुर्वन्ति, क्रमेण उपपादनं कुर्वन्ति, परन्तु वस्तुतः अविपश्चितः। कथं कुतः? भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। तया अपहृतचेतसां, तया वाचा तद्वाण्या अपण्डितानां वाण्या भोगैश्वर्यगतिं प्रति विद्यमानः एव अयं मार्गः, स एव उत्कृष्टः इत्येवं वदन्तः तया एव अपहृतचेतसां भोगैश्वर्यप्रसक्तानां तादृशानां कृते व्यवसायात्मिका बुद्धिः न विधीयते। व्यवसायात्मिका बुद्धिः न विधीयते, नैव उत्पन्नो भवति, न निष्पन्नो भवति इत्यर्थः। तेषां भोगैश्वर्यप्रसक्तानां भोगः तदर्थमैश्वर्यम्, ऐश्वर्येण पुनः भोगः तदर्थं पुनरैश्वर्यम् इति तत्रैव प्रकर्षेण सक्ताः निरताः। तया वाचा तादृशानां च पूर्वोक्तया तया वाचा पुष्पिता वाचा वेदवादरतानां च तया वाचा कावाक् क्रियाविशेषबहुला या वर्तते सा एव, तस्मादेव फलं स्वर्गादिकं तस्मात् अपरं किञ्चित् किमपि नास्त्येव इत्यादि वाचा इत्यर्थः। वाचा भोगैश्वर्यविषयया अपहृत आत्मज्ञानानां भोगैश्वर्ये एव निरताः, अतः चेतः तत्रैव लीनं परमपुरुषात् प्रकर्षेण हृतं भवति, अपकृष्टं भवति। अतः परमपुरुषात् अपहृतचेताः इमे इत्यर्थः। अपहृत आत्मज्ञानानां यथोदिता व्यवसायात्मिका बुद्धिः समाधौ मनसि न विधीयते। या तत्पूर्वमुक्ता निश्चयात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः सा मनसि न विधीयते, अपहृतचेतसां मनसि न विधीयते इत्यर्थः। समाधीयते अस्मिन् आत्मज्ञानम् इति समाधिः मनः, समाधौ मनसि न विधीयते इत्यर्थः। व्यवसायात्मिका बुद्धिः एतेषां मनसि न विधीयते, तेषां मनसि आत्मयाथात्म्यनिश्चयज्ञानपूर्वक मोक्षसाधनकर्मविषया बुद्धिः। व्यवसायात्मिका बुद्धिः इदं निखिलं कर्मादिकं मोक्षसाधनरूपेण एव भवेदित्याकारिका निश्चयात्मिका बुद्धिः न भवति। यतोहि आत्मतत्त्वविषयक यथार्थज्ञानमेव नास्ति। तदस्ति चेत् तदनन्तरं कदाचित् एतादृशी बुद्धिः समुद्भवेत्, परन्तु एतेषां कृते तु ज्ञानं पूर्णरूपेण, मनः पूर्णरूपेण
भोगैश्वर्यगतावेव अपहृतं वर्तते मनः। अतः निश्चयात्मिका बुद्धिः आत्मतत्त्वज्ञानपूर्वक मोक्षसाधनकर्मविषया बुद्धिः, मोक्षसाधनभूतकर्मविषया बुद्धिः। अग्निहोत्रादिकञ्च निखिलं वर्णोचितम् आश्रमोचितं नित्यनैमित्तिकादिकञ्च निखिलं मोक्षसाधनरूपेण इत्याकारिका बुद्धिः कदाचिदपि न उत्पद्यते। व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। मनसि एतादृशी बुद्धिः पक्वबुद्धिः, कर्मानुष्ठानविषया पक्वबुद्धिः, कर्मानुष्ठानविषया परमपुरुष अवाप्तिरूप परमपुरुष फलरूप फल अवाप्तौ विनियोगरूपा बुद्धिः। कर्मणः तत्र विनियोगः, मोक्षविनियोगः, मोक्षसाधनत्वेन रूपेण विनियोगबुद्धिः न उदेति न उत्पद्यते, कदाचिदपि न उत्पद्यते। अतः काम्येषु कर्मसु मुमुक्षुणा सङ्गः न कर्तव्यः। काम्यं कर्म वर्तते चेत् तत्र मुमुक्षुणा अधिका आसक्तिः न प्रदर्श्य इत्यर्थः। भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। अतः पुनः अर्जुनमेव उपदिशति। अतः हे अर्जुन निस्त्रैगुण्यो भव। कुतः? त्रैगुण्यविषया वेदाः। वेदाः त्रैगुण्यविषयाः। अतः त्वं निस्त्रैगुण्यो भव। निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। निर्योगक्षेम आत्मवान् भव। आत्मवान् भव। आत्मानं परमात्मानं अवाप्तु कामः भव। द्वन्द्वरहितो भूत्वा नित्यं सत्त्वगुणपरिपूर्णः सन् आत्मनः परमपुरुषस्य कृते एव योगक्षेमादिकं निखिलमपि कामयमानः भव। अथवा आत्मनः शरीरस्य कृते मास्तु, योऽयं जीवः आत्मा तत्कृते योगक्षेमादिकं कामयमानो भूत्वा आत्मवान् भव इत्यर्थः। निर्गतयोगक्षेमवान् भव। सांसारिकपदार्थानाम् अवाप्त्या एव योगः, तद्रक्षणेनैव क्षेमः इत्येतत् परिपूर्णरूपेण परित्यज्य आत्मवान् भव। आत्मानमेव इच्छन् तद्रतः एव भव। तदानीं स्ववर्णानुगुणत्वेन रूपेण, आश्रमानुगुणत्वेन रूपेण, दायित्वानुगुणत्वेन रूपेण प्राप्तं यत् युद्धं तदनुष्ठाने त्वत्कृते
विसङ्गतिः न भवति। एवम् अत्यन्त अल्पफलानि पुनर्जन्म प्रसवानि कर्माणि मातापितृसहस्रेभ्यः अपि वत्सरतरतया आत्मोज्जीवने प्रवृत्ताः वेदाः किमर्थं वदन्ति कथं वा वेदवेदिता वेदोदिता नित्याज्यतया उच्यन्ते इत्यत्राह। वेदवादरताः इति वदति, वेदः एव एवं वदति, तर्हि वेदः कथम् एवं रूपेण कथयेत्? अत्यन्तम् अल्पफलं कथं वा वेदः कथयेत्? तदपि पुनः पुनः जन्म एव प्राप्तुं योग्यरूपेण विद्यमानमेव खलु सुखादिकं ब्रवीति उपपादयति। शास्त्रं चेत् मुख्यं शास्त्रं वेदः एव। वेदादेव अन्येषामपि शास्त्रत्वं। तत्तादृशमिदं परमोत्कृष्टं शास्त्रं वत्सलतरतया भाव्यमानमिदं शास्त्रं। स्ववत्सलः पुत्रः एव अस्माकं परिरक्षणाय न भवति। पुत्रापेक्षयापि शतगुणितोत्तरक्रमेण शास्त्रम् इदं वत्सलतरं भवति, वत्सलतमं भवति। तादृशमिदं शास्त्रम् आत्मोज्जीवने एव खलु प्रवृत्ता भवेत्। तादृशाः इमे वेदाः किमर्थम् एवं रूपेण वदन्ति? कथं वा वेदोदितानि तानि त्याज्यतया उच्यन्ते भवता? वेदे एव प्रोक्तं खलु अग्निहोत्रादिकं निखिलं कमपि। तत् सर्वं तु मा कुरु इत्येव खलु वदति। तर्हि इति कदाचित् पुनः शङ्कायां सत्यां तद्वदति, हे अर्जुन निश्चैगुण्यो भव। यतोहि वेदः त्रैगुण्यविषयाः। त्रयो गुणाः त्रैगुण्यं सत्त्वरजस्तमांसि स्पष्टं। सत्त्वरजस्तमः प्रचुराः पुरुषाः। वयं सर्वेपि पुरुषाः सत्त्वरजस्तमः प्रचुराः अधिकाः। त्रैगुण्यशब्देन उच्यन्ते त्रैगुण्यविषयाः। सत्त्वरजस्तमप्रचुरपुरुषविषयाकाः वेदाः इत्यर्थः। तद्विषयाः वेदाः तमः प्रचुराणां रजः प्रचुराणां सत्त्वप्रचुराणां च वत्सलतरया एव हितम् अवबोधयन्ति वेदः। वेदः सत्त्वप्रचुरं रजप्रचुरं तमःप्रचुरं च कर्म उपपादयति। तदनुष्ठानार्थम् आदेशमपि यच्छति, विधानं करोति। तदनुगुणत्वेन रूपेण विहितम् अनुतिष्ठति चेत् तत्कृते तत्तादृशं फलादिकमपि उत्कीर्त्य तदेतन्मार्गेण अवाप्तं भवति इत्यादिकमपि स्पष्टयति। अतः वत्सलतरतया एव हितम् अवबोधयति वेदः, तत्र सन्देहो नास्ति। यदि येषां वेदानां स्वगुण आनुगुण्येन स्वर्गादिसाधनमेव हितं, स्वर्गादिसाधनमेव हितं न अवबोधयन्ति। स्वगुण आनुगुण्येन स्वर्गादिसाधनम् उपपादयति, परन्तु स्वगुण आनुगुण्येन स्वर्गादिसाधनमेव हितम् इति न अवबोधयति। तदपेक्षयापि उत्कृष्टं हितम् अवबोधयति इत्यर्थः। तदा एव ते सत्त्वरजस्तमः प्रचुरतया सात्विकफलमोक्षविमुखाः स्वापेक्षितफलसाधनम् अजानन्तः कामप्रावण्यविवशाः अनुपायेषु उपायभ्रान्त्या प्रविष्टाः प्रनष्टाः भवेयुः। यदि केवलं सत्त्वरजस्तमप्रचुरान् एव उपपादयति, यत् स्वर्गादिसाधनानामेव उपपादनं करोति, तदा एव
एते प्रनष्टाः भवेयुः। कुतः? सत्त्वरजस्तमःप्रचुरकर्मादिकमेव करोति। सर्वथा सात्विकप्रचुरं मोक्षादिफलरूपेण विद्यमानं यद्वर्तते तस्मात् विमुखाः भवन्ति। अतः अजानन्तः कामप्रामाण्यविवशाः भवन्ति। अनुपायेषु उपायभ्रान्त्या प्रविष्टाः भवन्ति। अग्निहोत्रादिषु सततम्। अतः त्रैगुण्यविषयाः वेदाः। त्वं तु निस्त्रैगुण्यो भव। इदानीं सत्त्वप्रचुरः त्वम्। अतः वर्धय, तदेव वर्धय, सत्त्वप्राचुर्यमेव वर्धय। पुनः रजस्तमः प्रभृतिप्रचुरो भूत्वा संसारकूपे एव निपतितो मा भव। इदानीं सत्त्वप्रचुरः त्वं तदेव वर्धय, न अन्योन्यसङ्कीर्णगुणत्रयप्रचुरो भव। अतः गुणत्रयप्रचुरः त्वं मा भव, न तत्प्राचुर्यं वर्धय इत्यर्थः। अतः सत्त्वगुणरमो तमोप्राचुर्यं मा वर्धय। निर्द्वन्द्वा भव, नित्यसत्त्वस्थो भव, निर्गतसकलसांसारिकस्वभावः भव, नित्यसत्त्वस्थः, गुणद्वयरहिततया रहित नित्यप्रवृद्धसत्त्वस्थो भव। नित्यसत्त्वस्थः इति चेत् नित्यं प्रवृद्धसत्त्वस्थः। प्रतिदिनं सत्त्वगुणः एव वर्धितः भवेत्। प्रतिक्षणं तत्तादृशः एव भूत्वा तदनुकूलादिकमेव अनुष्ठानादिकं कुरुष्व। कथम् इति चेत् निर्द्वन्द्वः नित्यसत्त्वस्थः निर्योगक्षेमः आत्मवान् भव, तदानीम् एतत् साधितं भवति। निर्योगक्षेमः आत्मस्वरूपतत्प्राप्त्युपाय बहिर्भूतानाम्। आत्मस्वरूपं उपायभूतं यद्वर्तते तदेव अनुतिष्ठेयम्। तद्बहिर्भूतानामर्थानां योगं प्राप्तिः, प्राप्तानाञ्च क्षेमं परिपालनं तत्परित्यज्य आत्मवान् भव, आत्मस्वरूप अन्वेषणपरो भव। अप्राप्तस्य प्राप्तिः योगः, प्राप्तस्य परिरक्षणं क्षेमः। निर्योगक्षेम आत्मवान् भव। आत्मबहिर्भूतविषयक वस्तु यद् प्राप्तिः एवञ्च प्राप्तस्य तस्य परिरक्षणम् इत्येतत् परित्यज इत्यर्थः। एवं वर्तमानस्य ते रजस्तमः प्रचुरता नश्यति। तमः प्रचुरता नश्यति, सत्त्वमेव विवृद्धं भवति। तदानीं समाधौ विहितः भवति। वेदे तु सर्वं प्रोक्तं खलु। वेदे उदितं सर्वं सर्वैः न ग्राह्यम्। अधिकारिभेदानुगुण्येन वेदः विभिन्नं विभिन्नेभ्यः अनुगृह्णाति। यः यत्कृते अर्हः यद्वाञ्छायां वर्तते यदपेक्षितं तत्र सः प्रवृत्तो भवति। तदपेक्षितम् उपपादितं तत्क्रमानुगुणं कृत्वा अवाप्नोति, अतः भवति। यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। सर्वतः सम्प्लुतोदके उदपाने यावान् अर्थः सर्वत्र जलेन पूर्णरूपेण आकीर्णं परितः
तर्हि निखिलं जलं मत्कृते अपेक्षितं वा? उदपानार्थं यावदपेक्षितं तावत् स्वीकरिष्यामि। मदीया जिह्वा पूर्णरूपेण शुष्का, कण्ठः शुष्का, तदर्थं जलं यावदपेक्षितं तावत् स्वीकरोमि। उदपाने यावान् अर्थः तावानेव। एवं विजानतः ब्राह्मणस्य कृते वेदेषु यावान् अर्थः तावानेव। अविपश्चित् सर्वं स्वीकृत्य व्यग्रो भूत्वा अवाप्तव्यमपि न अवाप्नोति। कदाचित् अवाप्तं चेदपि तत् न हि नित्यफलाय कल्पते। यथा सर्वार्थपरिकल्पने सर्वतः संप्लुतोदके उदपाने सर्वतः संप्लुतोदके उदपाने पिपासोः यावानर्थः यावदेव प्रयोजनं पानीयं तावदेव तेन उपादीयते। यावदादेयं तावदादाय निर्गच्छति, न सर्वं स्वीकरोति। एवं सर्वार्थपरिकल्पिते सर्वतः विद्यमाने सति सर्वेषु वेदेषु ब्राह्मणस्य विजानतः वैदिकस्य मुमुक्षोः यदेव मोक्षसाधनं तदेव उपादेयं। यत् मोक्षसाधनं तदेव उपादेयम्। राज्यकामादिकं नापेक्षितम्। अतः तदर्थं विश्वजिन्यायादिकं न कर्तव्यं। करोति चेदपि परमपुरुष आराधनरूपं कर्तव्यम्। अतः यदेव मोक्षसाधनं तदेव उपादेयं नान्यत्। यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः।